वंशोद्भवस्य नामधेयस्य धर्मपत्नी समेतस्य सह कुटुम्बानां क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थो धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थो श्री लक्ष्मीनारसिंह स्वामी संपूर्ण ग्रह प्रसाद सिद्ध्यर्थो श्री लक्ष्मीनारसिंह स्वामी देवता यथाशक्ति संभवद्भिः द्रव्यैः उपचारैः षोडश उपचार पूजनं च करिष्ये। तदङ्गकलशाराधनं करिष्ये। कलशे गन्धपुष्पाक्षते निक्षिपे। ॐ कलशस्य मुखे विष्णुकण्ठे रुद्रस्समाश्रितः मूले तत्र सुतो ब्रह्मा मध्ये मातृगणात्मतः उक्षौ सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो अथर्वणः अङ्गैः सहिताः सर्वे कलशाम्बुसमाश्रिताः। अत्र तिष्ठतु गायत्री शान्तिः पुष्टिकरे तथा आयान्तु दैवपूजार्थं दुर्दक्षयकारकाः। कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य श्रीगोविन्द गोविन्द गोविन्द పుష్పాక్షతాన్ గృహీత్వా ధ్యానం. అందరూ కూడా చేతులు జోడించి మనస్సులో శ్రీ విశ్వక్సేన భగవానుని మనసారా ధ్యానం చేసుకోండి. ఆ విశ్వక్సేనుల వారిని మనసులో తలుచుకోండి. ఓం యస్యద్విరదవక్త్రాద్యా పారిషద్యా పరశ్యతో నిఘ్నం నిఘ్నంతి సదతో విశ్వక్సేనం తమాశ్రయే. శ్రీ విశ్వక్సేనాయ నమః. ప్రార్థనా పూర్వక నమస్కారాం సమర్పయామి. పుష్పాక్షతాన్ గృహీత్వా ధ్యానం. లక్ష్మీ సమేతుడైనటువంటి నారసింహస్వామి ఆరాధన ప్రారంభమవుతుంది. మహాలక్ష్మీదేవిని ఆ నారసింహస్వామిని చేతులు జోడించి భక్తులందరూ కూడా మనసారా ఆ స్వామివారిని అమ్మవారిని ధ్యానం చేయండి. పుష్పాక్షతాన్ గృహీత్వా ధ్యానం. లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం దాసీభూతసమస్తదేవ వనితాం లోకైకదీపాంకురాం శ్రీమన్మందకటాక్షలబ్ధవిభవద్బ్రహ్మేంద్ర గంగాధరాం त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशो बाजमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां జగదీశ్వరీం తాం. నరసింహస్వామిని మనసారా ధ్యానం చేసుకోండి. ఓం ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖో నృసింహం భీషణం భద్రం మృత్యోర్మృత్యున్నమామ్యహం. శ్రీ లక్ష్మీనారసింహస్వామినే నమః. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి సువర్ణరత్నఖచితేమ సింహాసనార్థో పుష్పాక్షతాన్ సమర్పయామి. శ్రీ లక్ష్మీనారసింహస్వామినే నమః. పాదయోః పాద్యం సమర్పయామి. శ్రీ లక్ష్మీనారసింహస్వామినే నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. శ్రీ లక్ష్మీనారసింహస్వామినే నమః. ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. స్నపయామి. ఓం దక్షయోరావృణీమహే దాతుం యజ్ఞాయ దాతుం యజ్ఞపతయే దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వంజిగాతు భేషజో షణ్ణో అస్తు ద్విపదే శం చతుష్పదే. ఓం శాంతి శాంతి శాంతి. శ్రీ లక్ష్మీనారసింహస్వామినే నమః. స్నానం సమర్పయామి. స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. వస్త్రం అభివస్త్రాస్వదనాని యర్షాభిరేణోర్గదాం అభిచంద్రావర్తవేణో హిరణ్యాభ్యశ్వా ప్రధినో దేవసోమ. వస్త్రయుగ్మం సమర్పయామి. యజ్ఞోపవీతం వరమం పవిత్రం ప్రజాపతేర్యత్ సహజం పురస్తాద్. ఆయుష్యమగ్ర్యం ప్రతిమం చ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః. యజ్ఞోపవీతార్థం పుష్పం సమర్పయామి. గంధం గంధద్వారాంతురాదర్శాం నిత్యపుష్టాంగరీషిణీం ఈశ్వరీగో సర్వభూతానాం తామియోపర్పయే శ్రియం. శ్రీగంధాం ధారయామి. ఆయనేతే పరాయణే దుర్గారోహంతు పుష్పిణీః రాష్ట్ర పుండరీకాం సముద్రస్య గృహాయ మే. అలంకారార్థం అక్షతాం సమర్పయామి. అక్షతైః పూజయామి. పుష్పైః పూజయామి. లక్ష్మీ నృసింహ గోవింద యాదాద్రివాస గోవింద. धूपोऽयं प्रतिगृह्यताम्। दशाङ्गसहित धूपम् आघ्रापयामि। साक्षात् जगद्योतये नमः। प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। सद्यस्कालनैवेद्यम्। ॐ गायत्र्या प्रोक्ष्या यो देवस्विदास्माकं धियो धर्मादिगोचरा प्रेरयेत्तस्य यद्भर्गस्तद्वरेण्यमुपास्महे। अमृतमस्तोऽमृतोपस्तरणमसि अवदनाब्धौ वज्रोपहारान् निवेदयामि। ॐ स्वाहा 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 स्वाहा। ब्रह्मणे नमः। मध्ये मध्ये अमृतपानीयं समर्पयामि। उत्तरापोषणं समर्पयामि। हस्तो प्रक्षालयामि। पादौ प्रक्षालयामि। मुखे शुद्ध आचमनीयं समर्पयामि। ॐ ताम्बूलं पूगीफलैः कर्पूरैर्नागवल्लीदलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम्। श्रीलक्ष्मीनारसिंहस्वामिने नमः। मुखवासहित ताम्बूलं समर्पयामि। ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि। अथ नीराजनम्। मङ्गलं नरसिंहाय मङ्गलाय नित्याय नित्यवैभवशालिने नित्यवैभवधारिणे श्रीनृसिंहाय मङ्गलं। मङ्गलाचार्यपुरोगमैः मङ्गलम्। तद्विष्णो परमं पदं सदा पश्यन्ति सूरयः दिवेव चक्षुरात्रं तद्विप्रागो मन्योजागृहां सत्सविन्दते। विष्णोर्यत्परमं पदं पर्याप्यानन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति। सर्वस्याप्यै सर्वस्य हित्यै सर्वमेव तेनाप्नोति सर्वं जयति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। वज्रनखाय विद्महे तीक्ष्णगुष्ठाय धीमहि तन्नो नारसिंहः प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुभक्त्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। देवस्यानन्दभोगोऽस्तु देवदेव्याः अनन्तरब्धभोगोऽस्तु। तथास्तु। स्वस्ति प्रजाभ्य परिपालयन्तां नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः। सुखमस्तु। आचम्य प्राणानायम्य आचम्य हस्तं प्रक्षाल्य ॐ केशवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय नमः। पुनः हस्तं प्रक्षाल्य गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, श्रीकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, सङ्कर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षयाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषां विरोधेन पूजाकर्म समारभेत्। ॐ आगमार्थं तु देवानां गमनार्थं तु राक्षसां कुरुघण्टारं तत्र देवताः क्वाणलाञ्छनो। ॐ घण्टानादं कृत्वा दैवी गायत्रीश्छन्दः प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यो यो देवस्सविदास्माकं धियो धर्मादिगोचर प्रेरयेत् तस्य भर्गस्तद्वरेण्यमुपास्महे బ్రహ్మభూర్భువస్సువరో. అందరూ కూడా భక్తులందరూ కూడా మమ అనుకుని ఆ శ్రీ లక్ష్మీనారసింహస్వామి వారికి శిరస్సు వంచి నమస్కారం చేసుకోండి. మమ యజమానస్య సమస్త ఉపాత్తదక్షయ ద్వారా శ్రీ లక్ష్మీనారసింహస్వామి దేవతా ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణో రాజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్ధే శ్రీ శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే మేరోః దక్షిణదిగ్భాగే। श्री लक्ष्मीनारसिंहस्वाమి దివ్యచరణ సన్నిధో अस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये विशेषतः श्री विश्वावसु नाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाख मासे शुक्लपक्षे चतुर्दश्यां भानुवासरे स्वाति नक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ लोककल्याणार्थो समस्त जन संतोषकरणार्थो समस्त अतिवृष्टि अनावृष्टि बाधा निवृत्ति द्वारा सकल सस्य समृद्ध्यर्थो लोककल्याणार्थो श्री लक्ष्मीनारसिंहस्वाమి देवता संपूर्ण अनुग्रह कृपा कटाक्ष फल सिद्ध्यर्थो। అందరూ కూడా నృసింహ జయంతి విశేషమైన ఆరాధన మనం జరుపుకొనబోతున్నాం. సంకల్పంలో మీ మీ గోత్రములు, మీ ఇంటి పేరు, మీ కుటుంబ సభ్యుల స్మరణ చేసుకొని మమ సహకుటుంబం అని సంకల్పంలో అందరూ కూడా ప్రత్యక్షంగా పరోక్షంగా పాల్గొని ఈ నృసింహ జయంతి విశేషమైన పర్వదిన వేళ ఆ నరసింహస్వామి అనుగ్రహాన్ని పొందండి. భక్తి టీవీ ద్వారా వీక్షించే భక్తులు లక్ష్మీనారసింహస్వామి గోవింద గోవింద, యాదాద్రివాస గోవింద గోవింద, ప్రహ్లాద వరద గోవింద గోవింద, వరద గోవింద గోవింద, ఆచార్య వరద గోవింద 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 గోవింద.